much awaited annual speech in Sanskrit. धन्यवादः। प्रथमतः मातृवन्दनं तदनन्तरं गुरुवन्दनं तदनन्तरं सभावन्दनं च करिष्यामि। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्देऽहं संस्कृतमातरम्। सर्वे उच्चैः वदतु। If you will please repeat after me. वन्देऽहं संस्कृतमातरम्। वन्देऽहं संस्कृतमातरम्। वन्देऽहं संस्कृतमातरम्। अथ गुरुवन्दनं सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। नमः सर्वेभ्यः। अद्य शङ्करजयन्ती महोत्सवः अनुष्ठीयते। अस्मिन् समये अत्र आगच्छतः भक्तजनान् सर्वान् दृष्ट्वा महान् सन्तोषः जातः। अस्मिन् दिने शङ्करभगवत्पादानां कृते किञ्चिदिव वक्तुम् अवकाशं दत्तवन्तः लमाट् मन्दिरस्य प्रबन्धकेभ्यः धन्यवादं प्रकटीकर्तुम् इच्छामि। शङ्करभगवत्पादः केवलं 32 वर्षाणि एव जीवितवान् इति भवन्तः सर्वे अपि जानन्ति एव। बाल्यप्राये शैशव अवस्थायामेव सन्न्यासाश्रमं स्वीकृतवान्। माता आर्याम्बा अश्रुपूर्णा दुःखातुरा शङ्करं विसृतवती, देशान्तरं प्रेषितवती च। शङ्करभगवत्पादः तु अष्टवयस्कः बालकः निजगुरुं मेलितुं तथा उपदेशं स्वीकर्तुम् इष्टवान्। अतः गृहं त्यक्त्वा विधवां मातरम् एकाकीं त्यक्त्वा पादाभ्यामेव नर्मदा नदीतीरं प्राप्तवान्। भवन्तः सर्वे अपि चिन्तयतु, अष्टवयस्कः बालकः पादयात्रां कृत्वा पादाभ्यामेव नर्मदा नदीतीरं प्राप्तवान्। कालटीतः आरभ्य नर्मदा नदीतीरं प्राप्तवान्। तत्र एका गुहा आसीत्। गुहायाः लघुद्वारमपि आसीत्। शङ्करभगवत्पादः ज्ञातवान् यत् यः अष्टवयस्कः बालकः, परन्तु ज्ञातवान् यत् गुरु गोविन्दभगवत्पादः कुहरान्ते अस्ति इति। अतः गुरुं दृष्ट्वा नमस्कृत्य साष्टाङ्गप्रणाममपि कृतवान्। तत्समये उक्तवान्, भोः अहं भवतः शिष्यो भवितुम् इच्छामि इति। गोविन्दभगवत्पादः अविलम्बेन उक्तवान्, हे बाल, त्वं कः इति। तत्समये शङ्करस्य मुखात् सुन्दरमेकं पदम् अपसृतम्। तस्य नाम दशश्लोकी इति। तत्र 10 श्लोकाः सन्ति। प्रतिश्लोकस्यान्ते तदेकोवशिष्टः शिवकेवलोऽहम् इति समानानि पदानि दृष्टानि। पदश्रेणी अत्र भवति तदेकोवशिष्टः शिवकेवलोऽहम् इति। अथ श्लोकस्य अर्थः अपि पश्यामः। श्लोकरसं पिबामः। न भूमिर्न तेजो न वायुः न खं न इंद्रियं वा न तेषां समूहः
अनैकान्तिकत्वात् सुषुप्ति एकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। अद्वैत सिद्धान्ते नेति नेति इति वादः अस्ति. Just to deviate a little bit into English, this is deductive logic. Shankara Bhagavad at the age of 8 is arguing deductive, making deductive logic. Neti, neti, neti. Everything is negative, then there is only one thing that exists. That is what Parabrahma Swarupa. So the shloka is beautiful. Na bhumihi, na tejaha, na vayu. There is no earth, wind, fire, na indriyam, na tesham samuhaha. None of these exist. Sushupti eka siddha. Sushupti samaye eka siddha asti. Tad Parabrahma Swarupa. Tadanantaram na mata na pita va na devaha na lokaha na vedaha na yajnaha na tirtham bruvati sushuptau nirastati shunyatmakatva tadeko vashishtaha shiva kevaloham. माता न पिता न वेदाः अपि न सन्ति, यज्ञाः अपि न सन्ति, पुण्यतीर्थमपि नास्ति तत्र, परन्तु सुषुप्ति समये एकं ब्रह्मन् अस्ति. तद् एको अवशिष्टः, सः एव अवशिष्टः. अवशिष्टः means remaining. Everything is, nothing is there. एको वशिष्टः शिवः केवलोऽहम्. That is, Shiva is the only one existing. That is, I am that Shiva. Na cha urdhvam, na adha, na antaha, na bhahyam, na madhyam, na tiryam, na purvaparadit viyad vyapakatvat akhandeka rupaha tadeko vashishtaha shiva kevaloham. Na urdhvam, na adha, na purva, na aparadit parantu viyad vyapakatvat is not there. Up, down, east, west, but everywhere. Akhandeka rupaha tadeko vashishtaha shiva kevaloham. Finally, one of the most beautiful shlokas of Shankara. This is 10 shlokas, we don't have time for talk all about that. Na jagran na me swapnavo sushuptihi na vishvo na va taijaha prajniko va अविद्यात्मकत्वात् त्रयाणां तुरीयः तदेको वशिष्ठः शिवः केवलोऽहम्. चार्वाक सिद्धान्ते कायः एव सत्यं न मनः न बुद्धिः इति उच्यते. परन्तु अद्वैत सिद्धान्तप्रकारेण कायः अपि न सत्यं, मनः अपि न सत्यं, बुद्धिः अपि न सत्यं. सत्यं ब्रह्मैव सत्यं, जगन्मिथ्या ब्रह्मैव सत्यम् इति उच्यते. जागृत अवस्थायां मनः बुद्धिः तथा कायः अपि सर्वे कार्यं कुर्वन्ति. स्वप्न अवस्थायां केवलं मनः एव कार्यं करोति. सुषुप्ति अवस्थायां तु न मनः न बुद्धिः न कार्यः, परन्तु परब्रह्म स्वरूपः तत्र अस्ति. आनन्दनिद्रा इति श्रुतं वा? आनन्दनिद्रा. सुषुप्ति समये कथं न मनः न बुद्धिः न कायः, कथम् आनन्दनिद्रा भवितुं शक्यते? तदेव परब्रह्मस्वरूपं, परब्रह्म. अतः शङ्करः नेति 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 इत्युक्त्वा अन्ते अहं परब्रह्मस्वरूपम् इति उक्तवान्. तत् श्रुत्वा गोविन्दभगवत्पादः अतीव सन्तुष्टवान्. तदनन्तरं यः शिष्यः, ये बालकः अतीव बुद्धिमान्, ये श्रेष्ठः शिष्यः इति मत्वा दीक्षामपि दत्तवान्. उचितसमये दीक्षामपि दत्तवान्. चिन्तयतु, अष्टवयस्कः बालकः 10 श्लोकानि उक्त्वा तदनन्तरं दीक्षामपि प्राप्तवान् इति उक्त्वा अहं
विरमामि। नमः सर्वेभ्यः।